भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं
मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगी
भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं मृतं सत्या हि मृत्युः मृत्युञ्जयः स योगीन्द्रः सौभाग्यं मे प्रयच्छतु जीवयामास भर्तारं